ஸ்ரீ குருபோ நமஸ்ரீகணேஷா நமஸ்ரீ மகணபதி சகசிரநோத்தம் ஸ்ரீமேஷதிவியசிரமஸ் ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपक एकदंश्रुवक्रतुण्डो गजवक्त्रो महोदरक लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननक भीमः प्रमोद आमोद सुरानन्दो मदोत्कटक हे रम्ब शम्भरशम्भुर्लम्ब कर्णो बीरु मेघनादो घनञ्जयः विनायको विरूपाक्षो वीरशूरो वरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रसादनक रुद्रप्रियो गणाध्यक्ष उमापुत्रोगणाशनकुमारगुरुरीषाणपुत्रो मूषकवाहनक सिद्धिप्रियस्सिद्धिपतिस्सिद्धिस्सिद्धिविनायकः अविघ्नस्तुम्बुरुसिंहवाहनो मोहिनीप्रियः कटङ्कटुराजपुत्रशाकलस्सम्मितोमितः कूष्माण्डसामसम्भूतिर्दुर्जयो दुर्जयोजयः दुर्जयो भूपतिर्भुवनपतिर्भूतानां बो पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निर्गणि ज्येष्ठराजो सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूष दन्तभित् उमाङ्के कुतुकि मुक्तिदः कुलपालकः ण्डलीहारी वणमालीमणोमयकवैमुख्यकतदैत्यश्रीःपादाखतिजितक्षितिः सद्यो जातस्वर्णमुञ्जमेकली दुर्निमित्तकृत् दुःस्वप्नकृत्प्रसखनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्रादिवासो वीरासनाश्रयः पीताम्बरः कण्डरदः कण्डेन्दुकृतशेखरक चित्राङ्गश्यामदशनो बालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्तः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजि देवदेव प्राणदीपको वायुकीलकः विपश्चिद्वरदोणादो नादभिन्नबलाहक वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरक इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनक शम्भुवक्त्रोद्भवः शम्भुकोपक शम्भु कास्यभूः शम्भुतेजाशिवाशोकहारी गौरीसुखावख उमाङ्गमलजो गौरी तेजो भूस्वर्दुनीभवक यज्ञकायो महानादो गिरिवष्माशुभानन सर्वात्मा सर्वदेवात्मा ब्रह्मूर्धा ककुप्सृतिः ब्रह्माण्ड कुम्भश्चिद् व्योम बालसत्यशिरोरुख जगज्जन्म लयोन्मेषोऽज्ञर्क सोमदृक् गिरीन्द्रैः करदो धर्मा धर्मोष्टः साम बृंहितः ಗ್ರಹರ್ಷ ನೋವಾ ಜಿಹ್ವೋ ವಾಸವಸಿ ಕುಲಾಚಲಾಂಸ ಸೋಮಾರ್ಕ ಗಂಟೋ ಘಂಟೋ ರುದ್ರಶಿಧರ ನದೀನದ ಭುಜ ಸರ್ಪುಳೀಕಸ್ತರ ಕಣಕ भ्रूमद्यसंस्थितकरो ब्रह्मविद्यामदोदकः व्योमनाभिश्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्तयक्ष गन्धर्वरक्षहक्किन्नरमानुषक पृथ्वीकटिसृष्टिलिङ्गशैलोरुर्धस्रजानुकः पातालजङ्गो मुनिपात्कालाङ्गुष्टस्त्रयीतनुको ज्योतिर्मण्डललाङ्गूलो हृदयाला कृत्पद्मकर्णिकाषालि वियत्केलि सरोवरः सद्भक्तज्ञाननिगलः प्रतापी काश्यपसुतो गणपोविष्टपीबली यशस्वी धार्मिकस्वोजः प्रथमः प्रमतेश्वरः चिन्तामणिद्विपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोधृतपदो ज्वालिनीमौलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः सकामदायिनि पीठस्पुरदुग्रासनाश्रयः तेजोऽवतिशिरोरत्नं सत्यानित्यावतंसितक सविघ्ननाशिनि पीठस्सर्वशक्त्यम्बुजालयः लिपिपद्मासनादारो वर्णिधामत्रयालयः उन्नतप्रपदो गूढकुल्पस्संवृतपाष्णिकः पीनजङ्गश्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षाबृहद्भुजः पीनस्कन्दः कम्बुकण्ठो लम्बोष्टोलम्बनासिकः भग्नवामरदस्तुङ्गसव्यदन्तो महाकनुः ह्रस्वनेत्रयशूर्पकर्णो निबिडमस्तकः सर्पकारकटीसूत्रस्सर्पयज्ञोपवीतवान् सर्पकोटीरकटकसर्पग्रैवेयकाङ्गदक सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्बोष्टपल्लवः श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः श्वेता तपत्र सर्वावयव सम्पूर्ण श्वेतातपत्ररुचिरश्वेतचामरबीजितः सर्वावयवसम्पूर्णस्सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभा सर्वा समन्वितः सर्वमङ्गलमाङ्गल्यस्सर्वकारणं बीजा बीजापूरी गदादरः इक्षुचापदरशूली चक्रपाणिः सरोजभृत पाशी धृतोत्पलः शाली मञ्जरीभृत् स्वदन्तभृत् कल्पवल्लीधरो विश्वा भयदैकरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्री कम्बुधरो विधृतालीसमुद्गकः मातुलुङ्गधरश्च्यूत कलिकावृतकुटारवाण् पुष्करस्तस्वर्णघटीपूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायक रतिप्रियख महालक्ष्मीप्रियतमसिद्धलक्ष्मीमनोरम रमा रमेश पूर्वाङ्गो दक्षिणो मामघेश्वरः महीवराह वामाङ्गो रतिकन्दर्पपश्चिमः आमोदमोदजनः सप्रमोदप्रमोदनघ समेदितसमृद्धिश्रीहृद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताशयः मदनावत्या श्रिताङ्ग्रिः कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लवो भग्नसेवो निद्रमदद्रवक विघ्नकृन्निघ्नचरणो द्राविनी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुन्धरा मदोन्नद्धमहाशङ्कनिधिप्रभुः नमद्वसुमती मौली महापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्य शोचिश्केशकृश्रयक ईशानमुदा देवेन्द्र शिखः दिव्यास्त्राणां प्रयोगवित् वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिवारो विजया विजयावक अजितार्चितपादाब्जो नित्या नित्यावधंसितः विलासिनीकृतोल्लासशौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदसुमङ्गलसुमङ्गलक इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः सुभगासंश्रितपदो ललिता ललिताश्रयककामिनीकामनः कामकामिनीके लिलालितक सरस्वत्याश्रयो गौरीनन्दनश्रीनिकेतनक गुरुगुप्तपदो वाचा सिद्धो नलिनी नलिनीकामुको वामा रामो ज्येष्ठामनोरम रौद्रीमुद्रितपादाब्जो कुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणस्वाखाशक्तिस्सीलकः अमृताब्धिकृतावासो मदगूर्णितलोचनः उच्छिष्टगण गन, उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः अणपायोऽनन्तदृष्टिरप्रमेयोजरामरक अणाविलोप्रतिरतो ह्यच्युतोऽमृतमक्षरम् अप्रतर्त्योक्षयोज्यो नाधारो नामयोमलख अमोघसिद्धिरद्वैतमघोरोप्रमिताननक अणाकारोऽब्धिभूम्यग्निबलग्नो व्यक्तलक्षणक आधारपीठ आधार आखुकेतन आशापूरक आखुमहारथः इक्षुसागरमध्यस्त इक्षुभक्षणलालसः इक्षुचापातिरेकश्री इक्षु रिक्षुचापनिषेवितः इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः इद्मप्रियिडा भागयिडा दामेन्दिराप्रियः इक्ष्वाकुविघ्नविद्वंसी इति कर्तव्यतेप्सितः ईशान मौलिरीशान ईशानसुत ईतिका ईषनात्रय कल्पान्त ईशामात्रविवर्जितः उपेन्द्रौडु बृह्मौलिरुण्डेरकबलिप्रियः उन्नतानन उत्तुङ्ग उदारस्त्रिदशाग्रणीः ऊर्जस्वाणूष्मलमद ऊहापोहदुरासदः ऋग्यजुस्सामसम्भूतिर्हृद्धिसिद्धिप्रदायकः ऋजुचित्तैकसुलभ ऋणत्रयविमोचकः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिसुरद्विषां लुप्तश्रीर्विमुखार्चानां लुता विस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः येजिताखिलदैत्यश्रीरेदिताखिलसंश्रयख ऐश्वर्यनिधिरैश्वर्यमहि कामुष्मिकप्रदख ऐरं मदसमोन्मेष ऐरावत निबाननक ओङ्कारवाच्य ॐकार ओज स्वाणोषधीपतिः औदार्यनिधिरौदत्यदुर्य औन्नत्यनिस्वनक अङ्कुशसुरनागाणाम् अङ्कुशसुरविद्विषाम् अस्समस्तविसर्गान्तपदेषु परिकि

कल्वाटशृङ्गनिलयः कट्वाङ्गी कदुरासदक गुणाड्यो गखनो गो गद्यपद्य सुधार्णवक गद्यगानप्रियो गीतगीर्वाणपूर्वजः गुह्याचार गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाब्धिस्थो गुरुगम्यो गुरोर्गुरु घण्टा गर्गरि घटकुम्भो चण्डश्चण्डेश्वर सुकृ चण्डीशश्चण्डविक्रमः चराचरपतिश्चिन्ता मणिश्चर्वाणलालसख चन्दश्चन्दो वपुश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयक जपो जप परो जप्यो जिह्वासिंहासनप्रभुः जलज्जलुल्लसद्दान जङ्कारिभ्रमराकुलः टङ्कारस्पारसम्रावष्टङ्कारि मणिनोपुरः ठद्वयी पल्लवान्तस्थ सर्व मन्त्रैकसिद्धिदक डिण्डिमुण्डोडाकिनीशो डामरो डिण्डिमप्रियः ढक्काणिनादमुदितो डौको डुण्डिविनायकः तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्तानुप्रियस्तास्थावरं जङ्गमं जगत् दक्षयज्ञप्रमतनुदाता दानवमोहनक दयावान्दिव्य भव दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणधारणः दंश्रालग्नद्विपघटो देवार्थनृगजागृतिः धन धान्यपतिर्धन्यो दनदो धरणिधरक ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः नन्द्यो नन्दिप्रियो नादो नादमद्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्या नित्यो निरामयः परं व्योम परं दाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचकः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः प्रमाणप्रत्ययातीतः प्रणतातिनिवारणः फलहस्तपणिपतिः पेत्कारः पाणितप्रियः र्चिताङ्ग्रियुगलो बालकेलिकुतूहलीर्चितपदो ब्रह्मचारि बृहस्पतिः परोवलिमेखलः वृक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता ब्रूमद्य गोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमख मेखलावाण्मन्दगतिर्मतिमत्कमलेक्षणक महाबलो महावीर्यो महाप्राणो मखामनाख यज्ञो यज्ञपतिर्यज्ञगोप्तायज्ञफलप्रदख यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्ष्यं लक् लक्षप्रदो लक्ष्यो लयस्तो लयस्थो लड्डुकप्रियः लास्यपरो ला लाभकृल्लोकविश्रुतक वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विदाता विश्वतोमुखः वामदेवो विश्वनेता वज्रिवज्रनिवारणः विष्कम्बादारो विश्वेश्वरप्रभुः शब्दब्रह्मशमप्राप्य शम्भुशक्तिगणेश्वरः शास्ता शिखाग्रनिलयः शरण्यशिखरीश्वरः षडृतुकुसुमश्रग्विषडाधार षडक्षरः

साक्षी साक्षीसमुद्रमतनः स्वयं वेद्य स्वदक्षिणः स्वतन्त्रसत्यसङ्कल्पस्सामगानरतः सुखी हंसो हस्तिपिशाचीशो हवनं हव्यकव्यबुक् हव्यो हुतप्रियो हर्षो हृल्लेखामन्त्रमद्यगः क्षेत्रादिपक्षमाभर्ता क्षमापरपरायणः क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः धर्मप्रदोर्तदः कामदाता सौभाग्यवर्धनक विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदक आभिरुप्यकरो वीर विजयप्रदक सर्ववश्यकरो गर्भदोषक पुत्रपौत्रदक मेधादः कीर्तिदशोकहारी हारी दौर्भाग्य प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनक पराभिचार शमणो लवस्तुष्टिक्कलाकाष्ठानिमेषस्तत्परः क्षणः घटीमुहूर्तः प्रखरो दिवा नक्तमहर्निशम् पक्षो मासो वर्षं युगं कल्पो महालयः राशिस्तारातिर्योगो वारः करणमंशकं लग्नं होराकालचक्रं मेरुसप्तर्षयो ध्रुवक राकुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं जयत् गोरापोग्निर्मरुद्वो माहङ्कृतिः प्रकृतिः पुमान् ब्रह्म शिवो रुद्र शक्तिः सदा शिवक त्रिदशः पितरः सिद्धा यक्षा रक्षांसि किन्नराः साध्या विद्याधरा भूता मनुष्याः पशवः कगाः समुद्रा सरितशैलाः भूतं भव्यं भवोद्भवक साङ्ख्यं पातञ्जलं योगः पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरक आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम् वैखानसं भागवतं सात्वतं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनं शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षः भोगो योगः सत्यमनुर्महान् स्वस्ति हुम्पट् स्वदास्वाहा श्रौषड्वौषड्वषण्णमः ज्ञानं विज्ञानमानन्दो बोधस्संविच्छमो यमः एक एकाक्षराधारः एक एकाक्षरपरायणः एकाग्रदीरे कवीर एक एकानेकस्वरूपदृक् द्विरूपो द्विभुजोऽध्यक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिकः त्रिधामात्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः चतुर्थीपूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य कृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्च प्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्च शिवात्मकः षट्कोणपीठक्रधामान्थिभेदकः षडद्वद्वान्तविद्वांसी षडङ्गुलमहाहृदः षण्मुखः षण्मुखब्रतः ஷரிவாரித்த ஷ்டைரிவம்சி ஷூர்மீபய்தக்கூர் கர்மட் சாசிரய சலச்சர்த்தோருமல सप्तस्वर्लोकमुकुटस्सप्तसप्तिवरप्रदख सप्ताङ्गराज्यसुखदस्सप्तर्षिगणमण्डितक सप्त छन्दो निधिः सप्त होता सप्तस्वराश्रयख सप्ताब्दिकेलिकासारः सप्तमातृनिषेवितक सप्त छन्दो मोदमदस्सप्त छन्दो मखप्रभुः अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोग अष्टशक्तिसमृद्ध श्रीरष्टैश्वर्यप्रदायकः अष्टपीठोपपीठ श्रीरष्टमातृसमावृतक अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यकविप्रियक नव नवनिद्यनुशासिता नवद्वारपुराधारो नवाधारनिकेतनक नव नारायणस्तुत्यो नव दुर्गाणि सेवितः नवनाथमहानाथो नव नवरत्नविचित्राङ्गो नवशक्तिशिरोद्धृतक दशात्मको दशभुजो भुजो दशा दशाध्यायोदश प्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशा, दशा, दशाक्षर दशा शाव्यापि विग्रहः एकादशादिभिरुद्रैस्तुत एकादशाक्षरक द्वादशोद्दण्डदोर्दण्डो द्वादशान्तनिकेतनक त्रयोदशाभिधा भिन्नविश्वे देवादिदैवतं चतुर्दशेन्द्रवरदशचतुर्दश मनुप्रभुः चतुर्दशाद्यविद्याढ्यश्चतुर्दश जगत्प्रभुः साम पञ्चदश पञ्चदशी शीतांशुनिर्मलः षोडशादारनिलयः षोडशस्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदश सप्तदशाक्षरक अष्टादशद्वीपपतिरष्टादश पुराणकृत् अष्टादशौषधि सृष्टिरष्टादशविधिस्मृतक एकविंशः पुमाणेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशस्सप्तविंशतियोगकृत द्वात्रिंशद्भैरवादीशश्चतुस्त्रिंशन्महाहृदः षट्त्रिंशत्तत्त्वसम्भूतिर् अष्टात्रिंशत्कलात्मकः नमदेकोनपञ्चाशण्मरुद्वर्गनिरर्गलक पञ्चाशदक्षरश्रेणि पञ्चाशद् रुद्रविग्रहः पञ्चाशद्विष्णुशक्तिषः पञ्चाशण्मातृकालयः त्रिषष्ट्यक्षरसंश्रयः चतुष्षष्ट्यर्थनिर्नेता चतुष्षष्टिकलानिदिखि चतुष्षष्टिमखासिद्धैः योगिनी बृन्दवन्दितक अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनक चतुर्नवति मन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दशतधृतिशतपत्रायतेक्षणक शतानीकशतमकशत धारावरायुध सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशिषा पुरुषस्सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यस्सहस्राक्षबलापकः दशसहस्रफणभृत्पणिराजकृतासनक अष्टाशीतिसहस्राद्यमकर्षिस्तोत्रयन्त्रितः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलक शिवाभवाद्यष्टकोटिविनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिकी त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदक इति वैनायकम् ना सकस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यकं नरक करस्तं तस्य सकलमैहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशक मेधाप्रज्ञा धृतिः कान्तिस्सौभाग्यमतिरूपता सत्यं दयाक्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संयमनं विश्वसंवादो वेदपाटवं सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् औन्नत्यञ्चकुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता दान दान्यादि वृद्धिश्च सकृदस्य जपाद् भवेत वश्यं चतुर्विदं ऋणाम् जपादस्य प्रजायते